सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। वार्तावल्याः शुभाकांक्षिभ्यः प्रियदर्शकेभ्यः सहभावं प्रकटयन्तः नः सादरं प्रणतयः। स्वागतमस्तु समेषां भवताम्। अहमस्मि लता। अज्ञानतमः अपावृत्य प्रकाशमार्गं निर्दिशन्तः दर्शकाः अहं नीतीश भारद्वाजः अपि सादरम् अभिवन्दे। लते, सकलमपि संस्कृतवाङ्मयं वस्तुतः जीवनोपयोगी विषय सम्मिलितमस्ति। तत्र च भगवतः श्रीकृष्णस्य मुखात् निर्गता श्रीमद्भगवद्गीता न केवलं सामान्य जीवनं प्रत्युत योगिनाम् आचरणं सम्यक् जीवनदर्शनं च प्रस्तौति। यथा नाम अत्र अद्यतने सुभाषिते परिलक्ष्यते। समङ्काय शिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। रीढ़, गर्दन एवं सिर को सीधी रेखा में स्थिर रखकर योगी को चारों दिशाओं में न देखते हुए अपनी आंखों को नासिका के मूल अर्थात भौहों के मध्य बिंदु पर केंद्रित कर स्थिर होकर बैठ जाना चाहिए। Firmly holding the spine, neck and head erect and motionless, let the yogi focus his eyes at the starting place of the nose. That is the spot between the two eyebrows, and let him not gaze around in various directions. वीक्षकाः, क्रमः एषः आगतः अधुना केन्द्रज प्रभागान्तर्भूतानां प्रवाहिवार्तानां, यत्र वयम् आसप्ताहं घटितं प्रमुखघटना जातं संकलय्य प्रवाहिस्वरेण प्रसारयामः। आयान्तु दर्शकाः, साम्प्रतिक सप्ताहे कः अस्ति प्रमुख घटनाक्रमः इत्येव जानीमः अविलम्बं प्रवाहिवार्ता माध्यमेन। तृतीयवारं प्रधानमंत्री पद संभालनानन्तरं प्रधानमंत्री नरेन्द्र मोदी इटली देशे आयोजिते G7 इति शिखर सम्मेलने सफल सहभागितां समाचर्य स्वदेशं प्रत्यागतः। शिखर सम्मेलनं सम्बोधयन् प्रधानमंत्री मोदी ऊर्जा क्षेत्रम् अवलम्ब्य भारतस्य दृष्टिम् अथ आगामि 23 वर्षाणि यावत् विकसित भारतस्य संकल्पविषयम् उपस्थापितवान्। G7 इति शिखर सम्मेलनात् पृथक् प्रधानमंत्री तत्र अनेकेषां देशानां राष्ट्राध्यक्षैः समं द्विपक्षीयम् उपवेशनमपि समाचरितवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः राष्ट्रपति भवने प्रथमवारम् आयोजिते ओडिशा राज्यस्य रजपर्व समारोहे सम्मिलिता अभवत्। समारोहे विभिन्न कलाकारैः रजगीतस्य मयूरभञ्ज छाउ सम्बलपुरी कर्मादि नृत्यविधाः प्रस्तुताः। पुष्पैः आम्रपत्रैः च आयोजनस्थलं पारम्परिकरूपेण सज्जीकृतमासीत्। ओडिशा राज्यस्य प्रसिद्धपर्वसु अन्यतमं रजपर्व प्रावृट् सत्रारम्भे महता उल्लासेन परिपाल्यते। कुवैत देशस्य मंगफ नगरे षट्तलीये एकस्मिन् भवने दुरापन्नायां प्रचण्डाग्निकाण्ड दुर्घटनायां मृत्युङ्गतानां 45 भारतीयानां पार्थिववपूंषि विदेशराज्यमन्त्रिणः कीर्तिवर्धन सिंहस्य प्रयासपुरस्सरं विशिष्टविमानेन कोच्चिस्थलं प्रापितानि। मृतकानां परिवारेभ्यः च अन्तिमसंस्काराय समर्पितानि। राजधान्यां दिल्ल्यां प्रदूषणं न्यूनीकर्तुं दिल्ली प्रशासनेन समर एक्शन प्लान इत्याख्यम् अभियानमेकम् आरब्धम्। अभियानान्तर्गतं सकल प्रकारस्य प्रदूषणस्य निराकरणाय कठोरोपायाः कल्पिताः सन्ति। सम्पूर्णमपि उत्तरभारतं निदाघलहरी कारणात् पीडितमस्ति। तावत् उत्तरप्रदेशस्य प्रयागराज इत्यत्र सर्वाधिकं तापमानं, हरियाणा, चण्डीगढ़, दिल्ली, पूर्ववर्ति मध्यप्रदेशानाम् अनेकानि स्थलानि समेत्य पश्चिमोत्तरप्रदेश, बिहार राज्ययोः अपि विभिन्नेषु स्थलेषु अत्यधिकोष्णतापमानं समङ्कितं गतम्। मुम्बई नगरे आसप्ताहम् आचर्यमाणः 18 राष्ट्रिय चलच्चित्र महोत्सवः समारब्धः। एतस्मिन् महोत्सवे 59 देशानां 14,300 लघुकथादीनि चलच्चित्राणि प्रदर्शयिष्यन्ते। उद्घाटन चलच्चित्राणां दिल्ली, कोलकाता, चेन्नई, पुणे नगरेषु भविष्यति प्रदर्शनम्। संस्कृतेः समग्रतत्त्वानां तथ्यानां च प्रभावपूर्णरीत्या प्रदर्शनार्थं भाषायाः महत्त्वपूर्णं स्थानं ध्यात्वा कृतसङ्कल्पितेषु संस्थानेषु अन्यतमः विश्वहिन्दूपरिषदः संस्कृतविभागः मुख्यतया संस्कृतसम्भाषणे कुशलानां प्रशिक्षणार्थिनां समर्थसमूहं समये समये सज्जं करोति। एतस्मिन् हि क्रमे विश्वहिन्दूपरिषदः संस्कृतायामेन 11 दिवसीयस्य राष्ट्रियस्य आवासीय संस्कृतप्रशिक्षणवर्गस्य सफलायोजनम् अभवत्। कार्यक्रमस्य समापनसत्रे उपस्थिताः गणमान्याः शताधिक प्रशिक्षार्थिनः प्रबोधितवन्तः। व्यायामाल् लभते स्वास्थ्यं दीर्घायुष्यं बलं सुखम्
आरोग्यं परमं भाग्यं स्वास्थ्यं सर्वार्थ साधनम्। दर्शकाः, योगः मानवजीवनाय महत्त्वपूर्णा अप्रतिमा च साधना अस्ति। योगः अवसादस्य रोगाणां च अपाकरणे सहायकः तु अस्ति एव, सहैव जीवने सहैव गुणवत्तायाः अथ सम्पूर्णतया सुस्वास्थ्याय सुमार्गमपि द्योतयति। अद्यतने वृत्तप्रस्तुतिक्रमे योगविषयाधारितान् विषयान् प्रस्तोतुं विशेषतः सज्जमस्ति वार्तावलीदलम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। महर्षि पतञ्जलिना प्रदत्तः विशिष्टोपहारः अस्ति योगः। अयं हि जनसामान्यान् त्रिविधतापादिभ्यः संरक्षते। योगः भारतीय जीवनचर्यायाम् अन्वितः अस्ति। विश्वं च अधुना एतदर्थं भारतं भारतीय जीवनचर्यां च अनुसरति। महर्षि पतञ्जलिः यम नियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयोष्टावङ्गानि इत्थं योगस्य 8 अङ्गानि योगसूत्र ग्रन्थे प्रतिपादितवान्। एतेषु एव आसन प्राणायाम धारणादीनाम् अभ्यासः प्राचुर्येण लोके दृश्यमानः अस्ति। सम्प्रति सम्पूर्णे भारते न अपितु समग्रे विश्वे सर्वत्र योगशास्त्रस्य चर्चा सर्वत्र भवति। योगशास्त्रम् अस्माकं प्राणभूतशास्त्रम् अस्ति। अस्माकं गणितशास्त्रे किं भवति? अन्तराभावत्वम् इति योगत्वं। योगः कर्मसु कौशलम्। योगः समत्त उच्यते। महर्षि पतञ्जलिना कथितं योगः चित्तवृत्ति निरोधः। आसन्न प्रायः अस्ति पुनरपि अन्ताराष्ट्रियः योग दिवसः। प्रतिवर्षं जून मासिके 21 दिनाङ्के अन्ताराष्ट्रियः योग दिवसः आचर्यते इति विदितमेव। ऐषमः अस्ति एतस्य दिनविशेषस्य 10मं संस्करणम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रयासेन अयं दिवसः विश्वस्मिन् महोत्सवरूपेण आचर्यमाणः अस्ति। 15अधिक-2000तमे वर्षे जून मासिके 21 दिनाङ्के प्रथमवारम् अन्ताराष्ट्रियः योगदिवसः आचरितं गतः आसीत्। तदारभ्य विश्वस्मिन् उपद्विशत देशाः एतद्दिनम् आचरन्ति। प्रतिवर्षम् अन्ताराष्ट्रिययोगदिवसस्य एकः विषयः भवति। ऐषमः विषयः अस्ति स्वस्मै समाजाय च योगः। योगदिवसमालक्ष्य देशस्य विभिन्नराज्येषु कार्यक्रमाः प्रवर्तमानाः सन्ति। पुनः च आयोजनक्रमः एषः न केवलं देशपर्यन्तम् अपितु विदेशेषु अपि अन्ताराष्ट्रिययोगदिवसानुषङ्गेन योगशिबिराणि आयोज्यमानानि सन्ति। प्राशासनिकसंस्थाः, योगसंस्थाः अथ सर्वे अपि ऐषमः योगोत्सवम् आचरितुम् ऊर्जान्विताः सन्ति। पुनः च आयोजनक्रमः एषः न केवलं भारतदेशपर्यन्तम् अस्ति अपितु विदेशेषु अपि अन्ताराष्ट्रिययोगदिवसानुषङ्गेन योगशिबिराणि आयोज्यमानानि सन्ति। प्राशासनिकसंस्थाः, योगसंस्थाः अथ सर्वे अपि ऐषमः योगोत्सवम् आचरितुम् ऊर्जान्विताः सन्ति। भारतीय रिक्थभूतस्य योगस्य माहात्म्यं जानन्तः समे अपि लोकाः सुखिनः स्थातुं सततं योगशरणं किं वा योगेश्वर शरणम् आश्रयन्तः राजमानाः च आलक्ष्यन्ते। गवीषद्विवेदि विहितं वार्तावलीवृत्तं डीडी न्यूज़। जिन्होंने यूज किया है वो जानते हैं असली हींग का स्वाद। MDH सुपर हींग, शुद्धता का असली तड़का। MDH घुटना, कंधा या कमर,
चाहे जैसा हो दर्द। डॉक्टर ऑर्थो आपको देता है दर्द से पूरी आजादी। ये कोई टेम्पररी पेन किलर नहीं, आयुर्वेदिक औषधि है। बात जब पीढ़ियों के लिए बनने वाले घर की हो तो जिम्मेदारी बड़ी हो जाती है। गैलेंट समझता है ये जिम्मेदारी। अब डबल एम रिब्स के साथ गैलेंट एडवांस TMT रीबार, निर्माण का रियल हीरो। शुक्ला बता रहा था आपके बाबूजी ने जायदाद का कुछ हिस्सा नौकर के नाम कर दिया। अब नौकर हर काम अपना घर समझ के करेगा। समर कूल, जो हर दिल करे कबूल। अब छोलिया हो या लोबिया, सफेद चने या काले चने, सब कुछ मजेदार बने। You know it's only a drill, and yet you train like it is the real thing. Because one day, at a second's notice, it will be. One day, you'll come together as an invincible team, and every second you save will be a life saved. The Indian Air Force is looking for an exceptional team, a team that is truly a cut above. Join the Indian Air Force to be a cut above. देखो यार, जिंदगी का कोई भरोसा नहीं, पता नहीं कब फोटो पे हार चढ़ जाए और फैमिली का फ्यूचर, बच्चों की पढ़ाई खतरे में पड़ जाए। तो आज ही पॉलिसी बाजार से 1 करोड़ का टर्म लाइफ इंश्योरेंस कराओ, सिर्फ 525 रुपए महीने से शुरू। लाल रंग इसका अपार, तीखा कम है फिर भी स्वाद। MDH कश्मीरी। MDH। पुनरपि स्वागतं वार्तावली कार्यक्रमे समेषामपि दर्शकानां। योगाभ्यासेन जीवने शान्तिः, सन्तुलनम्, आनन्दः च आयाति। आत्मसमर्पणस्य, स्वाध्यायस्य च भावना विकसिता भवति। लते, योगमय एतस्मिन् वातावरणे अद्य त्रिज्या साक्षात्काराय योगविषये एव चर्चा भविष्यति वा? आम्, सत्यम्। अद्य त्रिज्या साक्षात्काराय अन्तर्जालमाध्यमेन अस्माकं सहयोगिना साधितसम्पर्कः अस्ति पारंपरिक गुरुकुल परिवेशे प्रशिक्षितः योग वेद वेदांतादि विज्ञान विशारदः डॉक्टर विनय चंद्र बनवाथी वर्यः। नमो नमः दर्शकाः। अद्य योग संवादार्थम् अस्माभिः सम्पर्कः साधितः अस्ति। असौ वर्तते प्रसिद्धः योगगुरुः अथ संस्कृतविद् अपि। असौ अस्ति अत्र उपस्थितः अस्मत् समक्षं डॉक्टर विनय चन्द्रवर्यः। महोदय, स्वागतमस्ति। अहं स्वागतं करोमि वार्तावल्यां। प्रथमप्रश्नः मम, यत् वस्तुतः येपि योगाचार्याः भवन्ति ते प्रायशः संस्कृताध्ययनं तथा न कुर्वन्ति, एवं तथा अनुभूतिः भवति, सर्वत्र दृश्यते अपि। परन्तु भवान् साक्षात् संस्कृतमपि अधीतवान्, अथ योगविषये अपि भवान् पारङ्गतः एव। विशेषेण ये योगाभ्यासं कुर्वन्ति तेभ्यो मम इदं वचनं भवति यत् निश्चयेन संस्कृतस्यापि अध्ययनं च कुर्वन्तु इति। यतोहि अद्य योगस्य विशेषे बहु महत्वाकांक्षा, योगस्य विषये आदरः, योगस्य विषये स्वीकारः बहु अस्ति सर्वत्रापि। यस्मिन् कस्मिन् देशे वा भवतु, प्रदेशे वा भवतु, योगस्य गतिः नास्ति इति न। एतादृश अवस्थायां बहूनां यदा योग अध्ययने अभ्यसने च आदरः वर्तते, तदानीम् अस्माकम् इदं दायित्वं भवति यत् अथेंटिक्, यत् ऋषिमूलं या विद्या वर्तते तदेव प्रदेया भवति। यदि आर्षविद्या देया, यदि ऋषिप्रणीत योगविद्या देया, तर्हि संस्कृत अध्ययनेन संस्कृतमाध्यमेनैव भवति। तो हि आसनानां नामानि वा भवन्तु, प्राणायामस्य विषये वा भवन्तु, अथवा विशेष तत्त्वशास्त्रस्य विषये वा भवतु, यदि सम्यक् अवगमनं ज्ञानं यदि भवेत् तर्हि संस्कृत अध्ययनम् अनिवार्यं भवति। तत्रापि योगस्य अभ्यासने, योगस्य पाठने च सांख्यदर्शनस्य परिचयः, योगदर्शनस्य परिचयः, योगसूत्राणाम् अध्ययनं, पुनः हठयोगे हठयोगप्रदीपिका आदि ग्रन्थानां च अध्ययनम् अनिवार्यमस्ति। अतः यदि एतत् पाठनीयम् अथवा पठनीयं चेत् संस्कृत अध्ययनम् अपेक्षितमेव। अतः संस्कृतस्य
योगस्य च अध्ययनं सममेव चलति इति मत्वा ये योगे आसक्ताः भवन्ति ते सर्वेऽपि संस्कृत अध्ययने अभ्यासे च प्रयासं कुर्युः इति मम निश्चिता मतिः। महोदय, अत्र भवता सैद्धान्तिकविषये तु बहु किमपि विज्ञापितं, परन्तु अहं प्रायोगिकविषये ज्ञातुकामः यत् श्वास प्रश्वास निश्वासादीनां तत्र का स्थितिः भवति योगाभ्यासक्रमे? सामान्यतया किं भवति, अस्माकं मनः अस्माकं श्वास प्रश्वास गत्योः उपरि न भवति। मनः तु अन्यत्र भवति, एतत् कार्यम् अत्यन्तं सहजरूपेण साक्षात् चलति। किन्तु यदा मनसः अवधारणम् एतस्य प्राणस्य गतेः उपरि भवति तदानीं सहजं मनः शान्तताम् आप्नोति। यदि वयं योग एनाटमी दृष्ट्या पश्यामः चेत् तत्र विशेषेण कार्यद्वयं देहे सर्वदा चलति। एकमस्ति स्टिमुलेटिंग एक्टिविटी, अपरमस्ति स्लोइंग डाउन एक्टिविटी इति। अर्थात् पैरासिम्पथेटिक एक्टिविटी यदस्ति तद् देहं शान्तं करोति, सिम्पथेटिक एक्टिविटी यदस्ति तद् देहे गतिम् आतनोति। वेगः गतिः इत्यादिकं सिम्पथेटिक एक्टिविटी कार्यं, शान्तता समाधानम् इत्यादिकं सर्वं पैरासिम्पथेटिक एक्टिविटी इति वदामः। अस्तु। यदा अस्माकं सिम्पथेटिक एक्टिविटी अधिकं भवति साक्षात् तत्र ज्ञायते श्वासगतौ व्यत्ययः भवति। अस्माकं श्वासः दीर्घः न भवति। यदा देहे अत्यन्तम् एक्टिविटी चलति, कार्यं चलति, तदानीं श्वासः बहु लघुः भवति। अनन्तरं तत्र स्थैर्यमपि न भवति, स्थिरता नास्ति, गौरवं नास्ति। एतद्द्वयम् एतस्य लक्षणं यत् देहः अत्यन्तं वेगेन कार्यं कुर्वदस्ति इति। देहः कदाचित् वेगेन कार्यं करोति चेत् चिन्ता नास्ति, तथैव कर्तव्यम्। पञ्चमापकं श्वास